രണ്ടാം അധ്യായം महिषासुरसैन्यवधम्। ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीरैर्देवसैन्यं पराजितम् जित्वा च सकलान् देवानिन्द्रो भून्महिषासुर ततः पराजिता देवा पद्मयोनीं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशा कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं च प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदन चकार कोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्तत निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरत निर्गतं सुमहत्तेज तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेज सर्वदेवशरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा यदभूच्चाम्भवं तेजस्तेनाजायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यमैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुव ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्य कौवरेण च नासिका तस्यास्तु दन्ता सम्भूता प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेज श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिव ततः समस्तदेवानां तेजोराशिसमुद्भवा तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्ण समुत्पाट्य स्वचक्रत शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशन मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधे वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिप ददौ तस्यै सहस्राक्षो खण्डामैरावताद्गजात्
कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकर कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा दिव्यं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजामाला शिरस्युरसि चापरा अददज्जलधिस्तस्यै पङ्कजं चादिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिप शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमा अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृष्णमापूरितं नभ अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोका समुद्राश्च चकम्बिरे चचालवसुधा चेलु सकलाश्च महीधरा जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तय दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारय सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुध आह किमेतदिति क्रोधदा भाष्य महिषासुर अभ्यधावदतं शब्दमशेषैरसुरैर्वृत स ददर्श ततो देवीं व्याप्तलोकत्रयां पादाक्रान्त्या नदभुवं किरीटोल्लिखिताम्बरा शोभिता शेषपाताला धनुर्जानि स्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिताम् ततः प्रववृते युद्धं तया देव्या सुरद्विषा शस्त्रास्त्रैर्बहुधा मुक्तैरादीपित दिगन्तरम् महिषासुरसेनानीश्चिक्षुराख्यो महासुर युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वित रथानामयुतैः षड्भिरुदग्राख्यो महासुर अयुध्यतायुतानां च सहस्रेण महाहनु पञ्चाश्चद्भिश्च नियुतैरसिलो महासुर अयुतानां शतैः षड्भिर्बाष्कलो युयुधेरणे गजवाजिसहस्रौघैरनेकैः परिवारित वृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो अयुतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारित अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु
रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुर तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिपुः शक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमु सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोजासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशन निःश्वासान् मुमुचेयांश्च युध्यमाना रणेऽम्बिका ते एव सद्यः सम्भूता गणाशतसहस्रश युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तः पटहान् गणा शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् खण्डास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् अकर्षयत् केचित् द्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोधिता निपातेन गदया भुवि शेरते वेमुश्च केचित् रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निराकृता शरौखेण कृता केचित् रणाजिरे सेनानुकारिण प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चित् बाहवच्छिन्ना छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्या महासुराः एकबाह्वक्षिचरणा केचित् देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीतपरमायुधाः न नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धा छिन्नशिरस खड्गशक्त्र्यूष्टिपाणय तिष्ठ तिष्ठेदि भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत् स महारण शोणितौघा महानद्य सद्यस्तत्र विसुस्रुवु मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निम्ने क्षयं यथा वह्निस्तृणदारुमहाक्षयम् स च सिंहो महानादमुत्सृजन् धुतकेसर शरीरेभ्योऽमरारीणामसूनिव विचिन्वती देव्या गणैश्च तैस्तत्र कृतं युद्धं तथासुरैः यथैषां तुष्टुभुर्देवा पुष्पवृष्टिमुचो दिवि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये
महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। मूनाम् अध्यायं महिषासुरवधम्। ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुर सेनानीश्चिक्षुरकोपाद्ययौ योद्धुमधाम्बिकाम्। स देवीं शरवर्षेण ववर्ष समरे असुर यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयद। तस्य छित्त्वा ततो देवी लीलयेव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनाम्। चिच्छेद च धनुः सद्यो ध्वजं चादिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः। स छिन्नधन्वा विरथो हताश्वो हतसारथी अभ्यधावत तां देवीं खड्गचर्मधरो असुर। सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सौव्ये देवीमप्यतिवेगवान्। तस्या खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचन। चिक्षेप च ततस्तत्तु भद्रकाल्या महासुर जाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात्। दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तेन तच्च तथा नीतं शूलं स च महासुर। हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगामगजारूढश्चामरस्त्रिदशार्दन। सोऽपि शक्तिमुमोचाध देव्यास्तामम्बिकाधृतं हुङ्गाराभिहतां भूमौ पातयामास निष्प्रभाम्। भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वित चिक्षेप चामरशूलं बाणैस्तदपि चाच्छिनत्। ततः सिंहः समुत्पत्य गजकुम्भान्तरस्थित बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिण। युध्यमानौ ततस्तौ तु तस्मान्नागान् महीं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः। ततो वेगाद्खमुत्पत्य निपत्य च मृगारिण करप्रहारेण शिरश्चामरस्य पृथक् कृतम्। उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हत दन्तमुष्टितलैश्चैव कराळश्च निपातित। देवी क्रुद्धा गदापातैः चूर्णयामास चोद्धतं बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम्। उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी। बिडालस्यासिना कायान् पातयामास वैशिर दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम्। एवं संक्षीयमाणे तु स्वसैन्ये महिषासुर माहिषेण स्वरूपेण त्रासयामास तान् गणान्। कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान्। वेगेन काश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले।
निपात्य प्रमथानीकमभ्यधावतसोऽसुर सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्य खुरक्षुण्णमहीतल शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गुलेनाहतश्चाभि प्लावयामास सर्वत धृतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ता शतशो निपेतुर्नभसोऽचलाः इति क्रोधसमाध्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वै पाशं तं बबन्ध महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहोऽभवत् सद्यो यावत् तस्याम्बिकाशिर छिनत्ति तावत् पुरुष खड्गपाणिरदृश्यत तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागज करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्दचासुरः सोऽपि बलवीर्यमदोद्धत विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितास्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवातिदेव्या वीर्येण संवृत अर्धनिष्क्रान्त एवासौ युध्यमानो महासुर तया महासिना देव्या शिरः छित्त्वा निपातित ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशत प्रहर्षं च परं जग्मु सकला देवतागणाः तुष्टुवुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। नालाम् अध्यायं शक्रादिकृत देवी स्तुति। ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुप्रणतिनं रशिरोधरां सा वाग्भिप्रहर्षपुलकोद्गमचारुदेहा देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या
तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नता स्म विदधातु शुभानि सान। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्रीस्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नता स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवातियानि सर्वेषु देव्यसुरदेवगणादिकेषु। हेतुः समस्तजगतां त्रिगुणापि दोषै न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या। यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतु उच्चार्यसे त्वमत एव जनैः स्वधा च। या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैः विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविमलर्घ्यजुषां निधानम् उद्गीतरम्यपदपाठवतां च साम्ना देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री। मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा। ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण। दृष्ट्वा तु देवि कुपितं भ्रुगुडीकराळम् उद्यच्छशाङ्गसदृशच्छवियन्न सद्य प्राणान्मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन। देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यतस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्ग धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना। धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृत प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदा ननु देवि तेन। दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थैः स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता।
एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहिता विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वहितेषु साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैददविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणाभयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके खण्डास्वनेन नः पाहि चापज्यानिस्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मां तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चितां जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैः त्रिदशैर्दिव्यैः धूपैः सुधूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच प्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देवाः ऊचु भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुर यदि वापि वरो देयस्त्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेधा परमापद यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्धिविभवैर्धनदारादिसम्पदा वृद्धये स्मत्प्रसन्ना त्वं भवेधा सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मना तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत् कथितं भूपा सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां
देवानामुपकारिणि तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। ॐ श्री महादेवी नमः।